द्रुह्यन्तीं हृद्रुहं मां द्रुतमनिलबलाद्रावयन्तीमविद्या निद्रां विद्राव्य सद्यो रचनपटुमथापाद्य विद्यासमुद्र वाग्देवी सा सुविद्या द्रविणदविदिता द्रौपदी रुद्रपत्न्यात् द्युद्रिक्ताद्रागभद्रा द्रहयतु दयिता पूर्वभीमाग्नया ते। याभ्यां शुश्रूषुरासीः कुरुकुलजनने क्षत्रविप्रोदिताभ्यां ब्रह्मभ्यां बृंहिताभ्यां चितिसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषाद्विवचनविषयाभ्यामुभाभ्याममूभ्यां तुभ्यं चक्षेमदेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु।